नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। आदि शिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां। परम पूज्यानां अस्मद् विद्या गुरूणां चरणारविन्दयोः साष्टांगं प्रणिपत्य पूज्यानां स्वामी चरणानां पाद पद्मयोश्च सश्रद्धं प्रणिपत्य अद्यतनं व्याख्यानं प्रारभे। ह्यः अस्माभिः विचारितमासीत् यत् अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इत्यस्मिन् सूत्रे प्रत्ययान्त तदादि पर्युदासः विवक्षितः वर्तते। तत्र च मनोरमाकृद्भिः प्रमाणम् उपस्थापितं कृत्तद्धित समासाश्च इति सूत्रे तद्धित ग्रहणम्। अयम् अभिप्रायः प्रत्ययान्त तदादि पर्युदासे कृत्तद्धित समासाश्च इति सूत्रे तद्धित ग्रहणं प्रमाणं भवति। यतोहि यदि प्रत्ययान्त पर्युदासः प्रत्ययान्त तदादि पर्युदासः न क्रियते, केवलं सूत्र घटक पदैः इत्युक्ते भगवता पाणिनिना यानि पदानि उच्चारितानि तैः उच्चरितैः पदैरेव अर्थः स्वीक्रियते, तथा सति सूत्रार्थो भवति। धातु भिन्नं प्रत्यय भिन्नं अर्थवत् शब्द स्वरूपं प्रातिपदिक संज्ञं भवति। तथा च उपगु ङस् अण् इत्यस्य समुदायस्य धातु भिन्नत्वात् प्रत्यय भिन्नत्वात् अर्थवत् शब्द स्वरूपत्वाच्च अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रेणैव प्रातिपदिक संज्ञा सिद्धा। तर्हि तस्यैव प्रातिपदिक संज्ञा विधानार्थं कृत्तद्धित समासाश्च इति सूत्रे तद्धित ग्रहणम् अनावश्यकम्
अर्थात व्यर्थम, तदेव व्यर्थी भूय ज्ञापयति यत् अर्थवत् सूत्रे भगवतः पाणिनेः प्रत्ययान्त तदादि पर्युदासोऽपि विवक्षितः। तस्य प्रत्ययान्त तदादेः लाभः कथं भवति इति अस्माभिः ह्यस्तने व्याख्याने अवगतम्, अतः पुनरुक्तिभिः तन्न व्याख्यायते। पुनश्च अत्र छात्राः शोधार्थिनः विद्वांसश्च प्रार्थ्यन्ते यदि क्वचित् अवगमः न भवति चेत् कृपया मां सूचयन्तु, अहं पुनः पुनः कथयिष्यामि, यतोहि भवतां कृते एव इयं कार्यशाला आयोजिता वर्तते। यदि भवताम् अवगमः न स्यात्, स्पष्ट प्रतिपत्ति वा न स्यात्, तर्हि वस्तुतः व्याख्यानस्य प्रयोजनं साफल्यं च न स्यात्स्यति। अतः पुनः पुनः शोधार्थिनः छात्राश्च निवेद्यन्ते यत् क्वचित् अवगमः न भवति चेत् तदानीमेव मां सूचयन्तु, अहं पुनः निवेदयिष्यामि, पुनः बोधयिष्यामि। तर्हि प्रत्ययान्त तदादि पर्युदासे प्रमाणं वर्तते कृत तद्धित समासाश्च इति सूत्रे तद्धित ग्रहणम् इदं प्रमाणमस्ति। इदानीं यः पूर्वपक्षी वर्तते स कथयति सिद्धान्तिनं यत् तद्धित ग्रहणं प्रत्ययान्त तदादि पर्युदासे प्रमाणं भवति सत्यं, किंतु अर्थवत् सूत्रे प्रत्ययान्त तदादि पर्युदासः मास्तु। केवलं प्रत्ययान्त पर्युदास एव भवतु। अर्थात कः अभिप्रायः, यदा प्रत्ययान्त तदादि पर्युदासः क्रियते तदा अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रस्य अर्थः भवति धातु भिन्नं प्रत्यय भिन्नं प्रत्ययान्त तदादि भिन्नं अर्थवत् शब्द स्वरूपं प्रातिपदिक संज्ञकं भवति। अयम् अर्थः भवति। यदा प्रत्ययान्त मात्र पर्युदासः क्रियते तदा सूत्रार्थः धातु भिन्नं, तदा प्रत्ययान्त तदादि भिन्नम् इति न वक्तव्यम्। सर्वोऽपि सूत्रार्थः तद्वदेव प्रत्ययान्त तदादि भिन्नम् इत्यस्य स्थाने प्रत्ययान्त भिन्नम् अयम् अर्थः वक्तव्यः। तथा च अधुना सूत्रार्थः कीदृशः जायते इति चेत् धातु भिन्नं प्रत्यय भिन्नं प्रत्ययान्त भिन्नं अर्थवत् शब्द स्वरूपं प्रातिपदिक संज्ञकं भवति इति सूत्रार्थः जायते। इदानीं प्रत्ययान्त तदादि पर्युदासः कर्तव्यः। प्रत्ययान्त पर्युदासो वा तत्र पूर्वपक्षी कथयति यत् प्रत्ययान्त तदादि पर्युदासे प्रक्रिया गौरवं भवति। कथं कृत्वा प्रक्रिया गौरवं, तर्हि प्रत्ययान्त तदादि एतादृशार्थ संपादनाय प्रत्यय ग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् इत्यनया परिभाषया तदाद्यंसः तदादि अयम् अंशः आनीयो भवति। तदनन्तरं तदादि विशेष्यक तदन्त विधौ प्रत्ययान्त तदादि अयम् अर्थः लभ्यते। यदा
प्रत्ययान्त अयमेव अर्थः क्रियते आवृत्तस्य प्रत्ययपदस्य तदा शब्दस्वरूपम् अध्याहृतं वर्तते। तर्हि अध्याहृतं शब्दस्वरूपमेव विशेष्यमादाय येन विधिस्तदन्तस्य इति सूत्रेण तदन्त विधौ प्रत्ययान्त अयम् अर्थः लभ्यते। तस्य नयर्थ भेदे अन्वये स्वीकारे प्रत्ययान्त भिन्नम् अयम् अर्थः लब्धुं शक्यते। तर्हि अस्मिन् कल्पे प्रत्यय ग्रहणे यस्मात् स विहितस्तदादेस्तदन्तस्य ग्रहणम् अस्याः परिभाषायाः अर्थवत् सूत्रे उपस्थितिः नकार्या भवति इति प्रक्रिया लाघवं वर्तते। अतः इति एकम्। अधुना प्रत्ययान्त तदादि पर्युदासे प्रत्ययान्त पर्युदासे वा तद्धित ग्रहणं प्रमाणं भवितुमर्हति। तद्धित ग्रहणस्य उभयथापि सार्थक्यं भवति। यदा प्रत्ययान्त तदादि पर्युदासः कृतः तदापि तद्धित ग्रहणम् आवश्यकं, यतः उपगु ङस् अण् इति तद्धितान्तस्य पूर्वसूत्रेण प्रातिपदिक संज्ञा न भवति। कथं? प्रत्ययान्त तदादि पर्युदासे सूत्रार्थः स्मरणीयः। सूत्रार्थः तदानीं भवति धातु भिन्नं प्रत्यय भिन्नं प्रत्ययान्त तदादि भिन्नं अर्थवत् शब्द स्वरूपं प्रातिपदिक संज्ञकं भवति। तर्हि उपगु ङस् अण् अयं समुदायः यद्यपि धातु भिन्नः प्रत्यय भिन्नः किन्तु प्रत्ययान्त तदादि भिन्नः न वर्तते। उपगु ङस् अणम् अयं उपगु ङस् अण् अयं समुदायः प्रत्ययान्त तदादि एव प्रत्ययान्त तदादिरेव वर्तते। प्रत्ययान्त तदादि इत्यस्य अर्थः यस्मात् प्रत्ययः विहितः स प्रत्ययः अन्तावयवः। तस्य प्रत्ययस्य प्रकृतिः आद्यावयवः। यस्य समुदायस्य स समुदायः प्रत्ययान्त तदादि समुदायः। पश्यन्तु अत्र तस्यापत्यम् इति सूत्रेण षष्ठ्यन्तात् समर्थ सुबन्तात् अपत्यम् इत्यर्थे अणप्रत्ययः विहितः। अर्थात् षष्ठ्यन्ता भिन्नं समर्थ सुबन्तं भवति उपगु ङस्। इदं षष्ठ्यन्ता भिन्नं समर्थ सुबन्तं तस्मात् अण् प्रत्ययः। तर्हि अण् प्रत्ययस्य प्रकृतिः का वर्तते? उपगु ङस्। इयम् अण् प्रत्ययस्य प्रकृतिः। तर्हि उपगु ङस् अयं समुदायः उपगु ङस् अण् इति समुदायस्य आद्यावयवो भवति। उपगु ङस् इत्यस्मात् षष्ठ्यन्त समर्थात् अण् प्रत्ययः विहितः। स अण् प्रत्ययः अन्तावयवः वर्तते। अतः उपगु ङस् अण् अयं समुदायः प्रत्ययान्त तदादि समुदायः कथ्यते। तर्हि उपगु ङस् अण् अयं समुदायः प्रत्ययान्त तदादिरेव वर्तते। प्रत्ययान्त तदादि भिन्नः नास्ति। अतः पूर्वसूत्रेण प्रातिपदिक संज्ञा भवितुं नार्हति। तस्य प्रातिपदिक संज्ञा च आवश्यकी। अतः कृत्तद्धित समासाश्च इति सूत्रे तद्धित ग्रहणेन तद्धितान्त तदादेः प्रातिपदिक संज्ञा विधानात् उपगु ङस् अण् इत्यस्य तद्धितान्त तदादित्वात् कृत्तद्धित समासाश्च इति सूत्रेण प्रातिपदिक संज्ञा भवति। तर्हि अस्माभिः एतेन किम् अस्माभिः ज्ञातं यत् यदा प्रत्ययान्त तदादि पर्युदासः क्रियते
तदानीमपि कृत्तद्धित समासाश्च इति सूत्रे तद्धित ग्रहणस्य वैयर्थ्यं न वर्तते। यदा प्रत्ययान्त पर्युदासः क्रियते तदापि तद्धित ग्रहणस्य वैयर्थ्यं नास्ति। कथम्? अधुना यदा प्रत्ययान्त पर्युदासः क्रियते तदानीं सूत्रस्य अर्थः धातु भिन्नं, प्रत्यय भिन्नं, प्रत्ययान्त भिन्नं, अर्थवत् शब्द स्वरूपं प्रातिपदिक संज्ञकं भवति। तर्हि प्रत्ययान्त इत्यस्य अर्थः प्रत्ययनिष्ठ चर्मावयवता निरूपकः समुदायः। यस्य समुदायस्य अन्तावयवः प्रत्ययः भवति स समुदायः प्रत्ययान्त इति कथ्यते। तर्हि उपगु ङस् अण् अयं समुदायः वर्तते। अस्य समुदायस्य अन्तावयवः अस्ति अण्, स च प्रत्ययः वर्तते। तर्हि प्रत्ययः अन्तावयवः यस्य समुदायस्य स समुदायः प्रत्ययान्तः इति कथ्यते। तर्हि उपगु ङस् अण् अयं समुदायः प्रत्ययान्तः एव वर्तते, प्रत्ययान्त भिन्नः नास्ति। अतः अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिक संज्ञा भवितुं नार्हति। तस्मात् तस्य प्रातिपदिक संज्ञा विधानार्थं कृत्तद्धित समासाश्च इति सूत्रे तद्धित ग्रहणम् आवश्यकम्। तर्हि अस्माभिः दृष्टं यत् पूर्वपक्षी कथयति यत् प्रत्ययान्त पर्युदासेऽपि तद्धित ग्रहणं प्रमाणं भवितुमर्हति, प्रत्ययान्त तदादि पर्युदासेऽपि तद्धित ग्रहणं प्रमाणं भवितुमर्हति। परं प्रत्ययान्त पर्युदासे प्रक्रियालाघवं वर्तते। अतः प्रक्रियालाघवात् अर्थवत् सूत्रे प्रत्ययान्त पर्युदास एव भवतु, प्रत्ययान्त तदादि पर्युदासः मास्तु इति पूर्वपक्षी कथयति। तस्मात् सिद्धान्तिना इदानीं किं वक्तव्यं यत् अर्थवत् सूत्रे प्रत्ययान्त तदादि पर्युदास एव अस्माकं विवक्षितः वर्तते, तस्य प्रयोजनं च सिद्धान्तिना वक्तव्यम् इति एकम्। द्वितीयं प्रत्ययान्त तदादि पर्युदासे प्रत्ययान्त पर्युदासे वा विशेषः वर्तते। यदा प्रत्ययान्त तदादि पर्युदासः क्रियते अर्थवत् सूत्रे तदा समास ग्रहणं नियमार्थं भवति। यदा प्रत्ययान्त पर्युदासः क्रियते तदा समास ग्रहणं विध्यर्थं भवति। कथं? पश्यन्तु। यदा प्रत्ययान्त तदादि पर्युदासः तदा राजन् ङस् पुरुषु अयं समुदायः प्रत्ययान्त तदादि भिन्नः वर्तते इति ह्यः अस्माभिः ह्यस्तने व्याख्याने अस्माभिः आलोचितं। कथं प्रत्ययान्त तदादि भिन्नः अयं समुदायः इति पुनः पुनः नोच्यते। तर्हि राजन् ङस् पुरुषु अयं समुदायः प्रत्ययान्त तदादि भिन्नः वर्तते, धातु भिन्नोपि अस्ति, प्रत्यय भिन्नः अपि वर्तते, एवञ्च अर्थवत् अर्थवान् अपि अस्ति। अतः तस्य राजन् ङस् पुरुषु इत्यस्य प्रातिपदिक संज्ञा अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रेणैव सिद्धा। तस्य प्रातिपदिक संज्ञा विधानार्थं पुनः कृतं समास ग्रहणं सिद्धे सति आरभमाणो विधिः नियमाय कल्प्यते इति नियमेन नियमार्थं भवति।
तर्हि प्रत्ययान्त तदादि पर्युदासे क्रियमाणे समास ग्रहणं नियमार्थम इति मनसि स्थापनीयम्। यदा प्रत्ययान्त पर्युदासः एव क्रियते तदा समास ग्रहणं विध्यर्थं भवति। कथं? प्रत्ययान्त पर्युदासे क्रियमाणे राजन ङस् पुरुषु इत्यस्य प्रातिपदिक संज्ञा अर्थवत् सूत्रेण सिद्धा नास्ति। कथं? यद्यपि राजन ङस् पुरुषु अयं समुदायः धातु भिन्नः प्रत्यय भिन्नः किंतु प्रत्ययान्त भिन्नः नास्ति। अयं समुदायः प्रत्ययान्त एव, यतोहि अस्य समुदायस्य अन्ताव्यवः सु वर्तते, स च प्रत्ययः। एवञ्च यस्य समुदायस्य अन्ताव्यवः प्रत्ययः भवति स प्रत्ययान्त एव कथ्यते। तर्हि राजन ङस् पुरुषु अयं समुदायः प्रत्ययान्त एव अस्ति, प्रत्ययान्त भिन्नः न वर्तते इति कृत्वा अर्थवत् सूत्रेण तस्य प्रातिपदिक संज्ञा न प्राप्नोति। अतः समासस्य प्रातिपदिक संज्ञा विधानार्थं कृत्तद्धित समासाश्च इति सूत्रे समास ग्रहणम् आवश्यकम्। तस्मात् समास ग्रहणस्य अस्मिन् पक्षे विध्यर्थत्वं वर्तते इति विशेषः। तर्हि इदानीं समास ग्रहणस्य नियमार्थत्वम् अंगीकार्यं विध्यर्थत्वं वा अंगीकार्यं। तर्हि सिद्धान्तिना झटिति वक्तुं शक्यते यत् भाष्यकारैः समास ग्रहणस्य नियमार्थत्वम् अंगीकृतम्। तर्हि भाष्य प्रामाण्यात् अस्माभिरपि समास ग्रहणस्य नियमार्थत्वमेव अंगीकरिष्यते। समास ग्रहणस्य नियमार्थत्वं तु प्रत्ययान्त तदादि पर्युदासम् अंतरेण न संभवति। अतः समास ग्रहणस्य नियमार्थत्वं यथा स्यात् तदर्थं पूर्व सूत्रे अर्थात अर्थवत् सूत्रे प्रत्ययान्त तदादि पर्युदास एव अस्माभिः क्रियते। तदुपरि पूर्व पक्षी वदेत् यत् भाष्यकारैरेव समास ग्रहणस्य विध्यर्थत्वं कथं नांगीकृतम्। तत्र पूर्व पक्षिणा त्रयः हेतवः प्रदर्श्यन्ते। कथं? प्रथमः हेतुः यत् कृत्तद्धित समासाश्च इति सूत्रे भगवता पाणिनिना समास ग्रहणं कृतं वर्तते। यदा प्रत्यय ग्रहणे यस्मात् सविहितस्तदादेश तदन्तस्य ग्रहणम् इत्यनया परिभाषया तदादेहे इत्यंशस्य उपस्थितिं कृत्वा तदादि विशेष्यक तदंत विधिञ्च कृत्वा प्रत्ययान्त तदादि भिन्नः अयम् अर्थः क्रियते। अर्थात प्रत्ययान्त तदादि पर्युदासः क्रियते तदानीं समास ग्रहणं व्यर्थं भवति। व्यर्थं सदैव नियमार्थं। तर्हि समास ग्रहणं व्यर्थं भवति। तर्हि अस्मिन् कल्पे कृत्तद्धित समासाश्च इति सूत्र घटक समासस्य वैयर्थ्यम्। यदा प्रत्ययान्त पर्युदासः क्रियते अर्थात परिभाषायाः उपस्थिति न क्रियते, उपस्थित्यभावे तदाद्यंशस्य उपस्थितिः न भवति, तदा समास ग्रहणं विध्यर्थम्। तर्हि कृत्तद्धित समासाश्च इति सूत्रे समास ग्रहणात् प्रत्यय ग्रहणे यस्मात् सविहितस्तदादेश तदन्तस्य ग्रहणम् अस्याः परिभाषायाः अर्थवत् सूत्रे उपस्थित्यभाव एव कल्प्यताम्। यं परिभाषा समास ग्रहणात् न प्रवर्तते अर्थात परिभाषायाः प्रवृत्तौ प्रतिबंधकं भवति समास ग्रहणम्।
अतः प्रतिबंधकवशात् परिभाषा न प्रवर्तते इति प्रथमः हेतुः। द्वितीयः हेतुः यत् अधुना समासग्रहणस्य एकस्मिन् पक्षे नियमार्थत्वमपि अस्ति, समासग्रहणस्य विध्यर्थत्वं वर्तते। भवन्तः वदन्तु कस्मिन् पक्षे समासग्रहणस्य नियमार्थत्वं केनचित् वक्तुं शक्यते? कस्मिन् पक्षे समासग्रहणस्य नियमार्थत्वं? हाँ, साधु सत्यम। यदा प्रत्ययान्त तदादि पर्युदासः क्रियते तदा समासग्रहणस्य नियमार्थत्वं, यदा केवलं प्रत्ययान्त पर्युदासः क्रियते तदा समासग्रहणस्य विध्यर्थत्वं। तर्हि इदानीं द्विधा स्थितिः समागता। समासग्रहणं नियमार्थमपि भवितुमर्हति, समासग्रहणं विध्यर्थमपि भवितुमर्हति। तर्हि समासग्रहणस्य नियमार्थत्वं विध्यर्थत्वं वा, तर्हि एका परिभाषा वर्तते, विधि नियम संभवे विधिरेव ज्यायान्। यस्य शास्त्रस्य विधित्वमपि संभवति, यस्य शास्त्रस्य नियम तस्यैव शास्त्रस्य यदि नियमार्थत्वमपि संभवति तर्हि विधित्वमेव स्वीकार्यम्। यथा भाष्यकारैः तथैव स्वीकृतम्। यथा एकं सूत्रं वर्तते, यस्य हलः इति सूत्रं वर्तते। अस्मिन् सूत्रे यदा अतो लोपः इत्यस्मात् सूत्रात् सिद्धान्ते यस्य हलः इति सूत्रस्य अर्थः वर्तते, हलः परस्य य अ इति संघातस्य लोपस्य सिद्धान्ते अयं सूत्रार्थः अस्ति। तत्र अतो लोपः इत्यस्मात् सूत्रात् यदा यस्य हलः इत्यस्मिन् सूत्रे अतः इति पदस्य अनुवृत्तिः क्रियते तदा हलः परस्य यकारावयवस्य अस्य लोपः स्यात् आर्धधातुके परतः इति सूत्रस्य अर्थः। तदानीं अतो लोपः इति सूत्रेण अकार लोपः सिद्ध एव, यतोहि आर्धधातुकोपदेश काले यददन्तं तस्य अकारस्य लोपः स्यात् आर्धधातुके परतः। तर्हि आर्धधातुके प्रत्यये परतः अकारस्य लोपः अतो लोपः इति सूत्रेण एव सिद्धः। तस्यैव अकारस्य लोप विधानार्थं कृतं यस्य हलः इति सूत्रं सिद्धे सति आरभमाणो विधिः नियमाय कल्प्यते इति नियमेन नियमार्थं स्यात्। तर्हि किम सारांशः कह जातः, यस्य हलः इति सूत्रे यदा अतुलोपः इत्यस्मात् सूत्रात् अतः इत्यस्य अनुवृत्ति क्रियते तदा यस्य हलः इति सूत्रं नियमार्थं भवति। यदा अनुवृत्तिः न क्रियते तदा हलः परस्य यस्य इत्युक्ते य अ इति समुदायस्य लोपः स्यात् आर्धधातुके। तर्हि य अ इति समुदायस्य लोपः केनचित् शास्त्रान्तरेण न प्राप्तः इति कृत्वा अपूर्वबोधकत्वात् यस्य हलः अयं विधिः विध्यर्थः भवति। अपूर्वबोधकत्वं हि विधिसूत्रत्वं। तर्हि यस्य हलः इति शास्त्रस्य अत इत्यस्य अनुवृत्ति पक्षे नियमार्थत्वम्, अत इत्यस्य अनुवृत्त्यभावे विध्यर्थत्वं। तर्हि भाष्यकारैः तस्य विध्यर्थत्वमेव अंगीकृतम्। विधि नियम संभवे विधिरेव ज्यायान् इति भाष्ये भगवता भाष्यकारेण यस्य हलः इति शास्त्रस्य विधित्वमेव सिद्धान्तितम्।
एकम, द्वितीयं हेतौ इति सूत्रं वर्तते। अनेन सूत्रेण तृतीया विभक्ति विधीयते। तर्हि अत्र हेतु शब्देन यदि शास्त्रीयस्य हेतु संज्ञकस्य ग्रहणं स्यात् तथा सति कर्तृकरणयोस्तृतीया इति सूत्रेण एव तृतीया सिद्धा। कथं? तत्प्रयोजको हेतुश्च इति सूत्रं वर्तते। तत्प्रयोजको हेतुश्च तच्छब्देन कर्ता परामृश्यते, एवंच कर्तुः प्रयोजकः हेतुः भवति। अण्यन्तस्थले देवदत्तः गच्छति तं यज्ञदत्तः प्रेरयति इति यज्ञदत्तः देवदत्तं गमयति। अत्र हेतुः वर्तते यज्ञदत्तः, स च कर्तृसंज्ञकः। यतोहि प्रकृत कर्ता इत्युक्ते प्रकृत धातुपात प्रधानीभूत व्यापाराश्रयः। अत्र गमि धातोः अर्थः उत्तरदेश संयोगानुकूल व्यापारानुकूल व्यापारः, स च व्यापारः यज्ञदत्ते वर्तते। अतः प्रकृत धातुपात प्रधानीभूत व्यापाराश्रयत्वात् यज्ञदत्तस्य कर्तृसंज्ञापि अस्ति, हेतुसंज्ञापि अस्ति। यदि हेतौ इति सूत्रे हेतु शब्देन हेतु संज्ञकः तत्प्रयोजको हेतुश्च इति सूत्रेण विधीयमानः हेतु संज्ञकः गृह्यते, तथा सति कर्तृकरणयोस्तृतीया इति सूत्रेण इव तृतीया विभक्तिः सिद्धा। तस्मादेव तृतीया विभक्ति विधानार्थं हेतौ इति सूत्रं नियमार्थं स्यात्। यदि हेतु शब्देन कारण सामान्यस्य ग्रहणं तदा कारण सामान्य बोधकात् प्रातिपदिकात् केनचित् सूत्रेण तृतीया विभक्तिः न सिद्धा वर्तते। अतः हेतौ इति सूत्रं विध्यर्थम्। अधुना नियमार्थत्व स्वीकारे दोषः कः भवति? तर्हि यदि तृतीया स्यात् तर्हि हेतु संज्ञकादेव, तर्हि तत्प्रयोजको हेतुश्च इति सूत्रेण यस्य हेतु संज्ञा विहिता तस्मात् तु तृतीया भवितुमर्हति, किंतु पुण्येन दृष्टो हरिः। अत्र पुण्य शब्दात् तृतीया भवितुं नार्हति, यतोहि तत्प्रयोजको हेतुश्च इति सूत्रेण पुण्य शब्दस्य पुण्य पदार्थस्य हेतु संज्ञा न विहिता। अतः अत्र तृतीया न स्यात्। तथा च भाष्यकारैः हेतौ इति सूत्रस्य विध्यर्थत्वमेव अंगीकृतम्। तर्हि द्वयोः स्थलयोः अस्माभिः किं दृष्टम्? यस्य हलः इति शास्त्रस्य नियमार्थत्वं विध्यर्थत्वं च भवितुमर्हति, तर्हि तत्र विधि नियम संभवे विधिरेव ज्यायान् इति परिभाषाम् अंगीकृत्य भाष्यकारैः विधित्वमेव अंगीकृतम्। एवमेव हेतौ इति सूत्रे हेतु शब्देन हेतु संज्ञकस्य ग्रहणे सति हेतौ इति सूत्रस्य नियमार्थत्वं, कारण सामान्यवाचि हेतु शब्दस्य ग्रहणे तु विध्यर्थत्वं, तर्हि हेतौ इति सूत्रस्य विध्यर्थत्वमेव वर्तते, न तु नियमार्थत्वं। तर्हि यस्य विधेः नियमार्थत्वमपि संभवति विध्यर्थत्वमपि संभवति तस्य विधेः विध्यर्थत्वमेव भाष्यकारैः स्वीकृतं वर्तते।
तर्हि इदानीं अत्र प्रकृतस्थले प्रत्ययान्त तदादि पर्युदासे समासग्रहणस्य नियमार्थत्वं संभवति, प्रत्ययान्त पर्युदासे समासग्रहणस्य विध्यर्थत्वं संभवति। तर्हि भाष्यकारैः यः सिद्धान्तः उपस्थापितः विधि नियम संभवे विधिरेव ज्यायान्, तेन सिद्धान्तानुसारेण समासग्रहणस्य विध्यर्थत्वमेव उचितं, न तु नियमार्थत्वं। तस्मात् प्रत्ययान्त पर्युदास एव भवतु। अत्र भवतां प्रश्नः स्यात् यत् विधि नियम संभवे विधिरेव ज्यायान्, तत्र हेतुः कः? यस्य शास्त्रस्य विधित्वमपि संभवति नियमार्थत्वमपि संभवति, तस्य शास्त्रस्य विधित्वमेव उचितं, तत्र कः हेतुः? तर्हि अत्र किञ्चित् उच्यते, व्याकरण शास्त्रे नियम शब्देन परिसंख्या विधिरेव अभिप्रेतो वर्तते। मीमांसा शास्त्रे परिसंख्या इत्युक्ते विधिरत्यन्तम् अप्राप्तौ नियमः पाक्षिके सति तत्र च अन्यत्र च परिसंख्येति गीयते। अत्यंत अप्राप्तौ विधिः यथा इको यणचि अजव्यवहित पूर्वत्व विशिष्टस्य इकस्थाने यणादेशः केनचित् अन्येन शास्त्रेण न प्राप्तः, अतः इको यणचि इत्यस्य विधित्वं विधिरत्यन्तम् अप्राप्तौ। नियमः पाक्षिके सति, यत्र पाक्षिकी प्राप्तिः भवति, पाक्षिकी अप्राप्ति वा तत्र नियम विधि। नियम विधेः उदाहरणमस्ति व्रीहीन् अवहन्ति, अयं नियम विधिः। तत्र पुरोडाशार्थं व्रीहेः अवहननं कर्तव्यं। तर्हि व्रीहेः तुषविमोकः नख विदलनेन, एकैकं व्रीहिम् उत्थाप्य एवं नख विदलनेनापि तुषविमोकः कर्तुं शक्यते। एवञ्च अवहननेन उत्खल उत्खल भवति, तत्र व्रीहिं संस्थाप्य मुसलेन यदि एवं आघातः क्रियते चेत् तुषविमोकः भवति। तर्हि तुषविमोकः यदा नख विदलनेन क्रियते तदानीम् अवहननस्य प्राप्तिः नास्ति। यदा अवहननेन तुषविमोकः क्रियते तदा नख विदलन रूप साधनस्य प्राप्तिः न वर्तते। तर्हि अत्र पाक्षिकी प्राप्तिः इत्युक्ते एकस्मिन् पक्षे तुषविमोकार्थं नख विदलन रूप साधनस्य प्राप्तिः, अपरस्मिन् पक्षे अवहननस्य प्राप्तिः। यदा नख विदलनस्य प्राप्तिः अस्ति तदानीम् अवहननस्य प्राप्तिः न, यदा अवहननस्य प्राप्तिः वर्तते तदानीं नख विदलनस्य प्राप्तिः नास्ति। एवञ्च अत्र पाक्षिकी प्राप्तिः पाक्षिकी अप्राप्तिश्च अस्ति। तर्हि तत्र नियम विधिः। तत्र च अन्यत्र च प्राप्तौ परिसंख्येति गीयते। यथा पंच पंच नखाः भक्ष्या, अयं विधिः परिसंख्या विधिः वर्तते। तत्र रागादिना पंच नख युक्तानाम् अपि मांस भोजनं प्राप्तम्, एवञ्च पंच नखेतराणामपि मांस भोजनं प्राप्तम्। तर्हि तत्र च अन्यत्र च प्राप्तौ, तत्र इत्युक्ते पंच नख युक्तानां मांस भोजनं प्राप्तम्,
अन्यत्र इत्युक्ते पञ्चनखेतराणाम् अपि मांसभोजनं प्राप्तम्। तर्हि पञ्चनखाः भक्ष्याः अयं विधिः परिसंख्या विधिः। व्याकरणशास्त्रे अपि समास सिद्धान्ते समासग्रहणं नियमार्थं भवति। तर्हि अत्र नियम इत्युक्ते न नियमविधिः, नियमः पाक्षिके सति इति लक्षणलक्षितः नियमविधिः न अपितु परिसंख्या विधिरेव। कथं परिसंख्या कथम् अस्ति? तर्हि अत्र समासस्य यथा समासस्य इत्युक्ते राजन्ङस् पुरुषु इत्यस्य यदा अर्थवत् सूत्रेण प्रातिपदिक संज्ञा यथा प्राप्ता तदवत् रामो गच्छति इति वाक्यस्यापि प्रातिपदिक संज्ञा प्राप्ता वर्तते। यतोहि रामो गच्छति अयं समुदायः अपि धातु भिन्नः, प्रत्यय भिन्नः, प्रत्ययान्त तदादि भिन्नः, अर्थवांश्च वर्तते इति कृत्वा समासस्यापि प्रातिपदिक संज्ञा अर्थवत् सूत्रेण प्राप्ता, अर्थवत् सूत्रेण प्राप्ता, वाक्यस्यापि प्रातिपदिक संज्ञा अर्थवत् सूत्रेण प्राप्ता इति कृत्वा तत्र च अन्यत्र च प्राप्तौ। तत्र इत्युक्ते समासेऽपि प्रातिपदिक संज्ञा प्राप्ता, वाक्ये अन्यत्र समासातिरिक्ते वाक्येऽपि प्रातिपदिक संज्ञा प्राप्ता, तदा समासग्रहणं नियमार्थम इत्युक्ते परिसंख्या विधिः भवति। नियम विधि कथं नास्ति? यतोहि अत्र पाक्षिका प्राप्तिः न वर्तते। कथं पाक्षिका प्राप्तिः इत्युक्ते यस्मिन् काले समासस्य प्रातिपदिक संज्ञायाः प्राप्तिः तस्मिन् काले वाक्यस्य प्रातिपदिक संज्ञायाः प्राप्तिः नास्ति इति वक्तव्यम्। किन्तु तथा न वक्तुं शक्यते। यतोहि शास्त्राणां स्योद्देश्यतावच्छेदकावच्छिन्य प्रवृत्तिः इति नियमः। अधुना अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति शास्त्रस्य उद्देश्यतावच्छेदकं किमस्ति? धातु भिन्न प्रत्यय भिन्न प्रत्ययान्त तदादि भिन्नार्थवत् शब्दस्वरूपत्वम्। एवंच यः धातु भिन्नः प्रत्यय भिन्नः प्रत्ययान्त तदादि भिन्नः अर्थवान् समुदायः भविष्यति, तत्र धातु भिन्न प्रत्ययान्त तदादि भिन्नार्थवत् शब्दस्वरूपत्वं स्थास्यति। तर्हि राजन्ङस् पुरुषु इत्यत्र यथा धातु भिन्न प्रत्ययान्त तदादि भिन्नार्थवत् शब्दस्वरूपत्वं वर्तते, तद्वत् वाक्येऽपि धातु भिन्न प्रत्यय भिन्न प्रत्ययान्त तदादि भिन्नार्थवत् शब्दस्वरूपत्वम् अस्ति। अतः अर्थवत् शास्त्रीयोद्देश्यतावच्छेदकं यत् धातु भिन्न प्रत्ययान्त तदादि भिन्नार्थवत् शब्दस्वरूपत्वं तस्य उभयत्रापि सत्वात् अर्थवत् शास्त्रीयोद्देश्यतावच्छेदकाक्रान्तं समासः वाक्यञ्च भवति इति कृत्वा एककालावच्छेदेनैव समासस्य अथ च वाक्यस्य प्रातिपदिक संज्ञायाः प्राप्तिः अस्ति। अतः अत्र पाक्षिका प्राप्तिः पाक्षिक प्राप्तिश्च वक्तुं न शक्यते इति कृत्वा अयं विधिः नियमः पाक्षिके सति इति लक्षणलक्षितः नियम विधिः न वर्तते, अपितु तत्र च अन्यत्र च परिसंख्येति गीयते इति मीमांसा शास्त्रीय लक्षणलक्षितः परिसंख्या विधिरेव अस्ति। तर्हि विधि नियम संभवे इत्यत्र नियम शब्देनापि परिसंख्या विधिः गृह्यते। तर्हि इदानीं यस्य विधित्वं संभवति नियमार्थत्वमपि संभवति तत्र तस्य शास्त्रस्य विधित्वमेव स्वीकार्यं। तत्र कः हेतुः? तर्हि उच्यते यदि नियमार्थत्वम् अंगीक्रियते तर्हि त्रयः दोषाः आयान्ति। यतोहि
परिसंख्या विधौ त्रयः दोषाः मीमांसकानामपि अभिष्टाः वर्तन्ते। परिसंख्या विधौ त्रयः दोषाः भवन्ति। के दोषाः तर्हि अत्र प्रथमः दोषः यदि परिसंख्या विधिः नियम विधि इत्युक्ते परिसंख्या विधि इति मनसि स्थापनीयम्। तर्हि प्राप्तबाधः इति प्रथमः दोषः। प्राप्तस्य बाधः करणीयः भवति। कथम्? अधुना पश्यन्तु। समासग्रहणं नियमार्थं वर्तते, तर्हि यदा समासग्रहणं नियमार्थं भवति तर्हि व्यावृत्तिः कस्य भवति? वाक्यस्य व्यावृत्तिः भवति। समासग्रहणं यदि नियमार्थं भवति तर्हि वाक्यस्य व्यावृत्तिः। वाक्यस्य कथं व्यावृत्तिः इति सिद्धान्तकौमुद्यां भवद्भिः पठितमेव वर्तते। यत्र संघाते पूर्वो भागः पदं तस्य चेत् तर्हि समासस्यैव तेन वाक्यस्य न। तर्हि वाक्यस्य प्रातिपदिक संज्ञायाः प्राप्तिः आसीत्, किन्तु यदा समासग्रहणं नियमार्थं भवति तदा वाक्यस्य प्रातिपदिक संज्ञायाः बाधः भवति इति कृत्वा प्राप्तबाधः। अनुवादकत्वञ्च इति द्वितीयः दोषः। अधुना अर्थवत् सूत्रेण समासस्य वाक्यस्य च प्रातिपदिक संज्ञा प्राप्ता वर्तते। तर्हि समासस्य प्रातिपदिक संज्ञा प्राप्ता एव, तामेव प्रातिपदिक संज्ञाम् अनुवदति समासग्रहणम्। अपूर्व बोधकत्वं न वर्तते, यतोहि समास ग्रहणाभावे ही समासस्य प्रातिपदिक संज्ञा अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रेण सिद्धा आसीदेव। तां सिद्धामेव प्रातिपदिक संज्ञां पुनः समासग्रहणं वदति। तर्हि अत्र समासग्रहणस्य प्रातिपदिक संज्ञा विषये अनुवादकत्वं वर्तते, न तु विधायकत्वम् इति द्वितीयः दोषः। वाक्याध्याहारश्च अश्रुतकल्पना। अश्रुतकल्पना इत्युक्ते यस्य श्रवणं न वर्तते तस्य कल्पना करणीया भवति। श्रवणं कस्य नास्ति? पश्यन्तु, समासग्रहणं नियमार्थं भवति, तर्हि नियम शरीरं कीदृशं वर्तते? यत्र संघाते पूर्वो भागः पदं तस्य चेत् तर्हि समासस्यैव। तर्हि यत्र संघाते पूर्वो भागः पदं तस्य चेत् तर्हि समासस्यैव। एतादृश वाक्यार्थ बोधकं किंचित् पदम् अर्थवत् सूत्रे कृत्यर्थित समासाश्च इति सूत्रे वा भगवता पाणिनिना नोच्चरितं वर्तते। तर्हि अश्रुतायाः कल्पना कर्तव्या भवति। अश्रुत कल्पना। यत्र संघाते पूर्वो भागः पदं तस्य चेत् तर्हि समासस्यैव। एतादृशार्थ बोधनाय किंचित् पदं न श्रुतं वर्तते। समासग्रहणं यदा नियमार्थं भवति तदा एव अयमर्थः निर्गतो भवति। तादृश अर्थबोधकं पदं किंचित् श्रुतं न वर्तते। कथं कृत्वा अयमर्थः निर्गतो भवति? तर्हि नियमशास्त्राणां द्विधा प्रवृत्तिः भवति, विधिमुखेन निषेधमुखेन च। यत्र विधिमुखेन प्रवृत्तिः न संभवति तत्र निषेधमुखेन प्रवृत्तिः क्रियते। यत्र तु विधिमुखेनैव प्रवृत्तिः तत्र विधिमुखेनैव प्रवृत्तिः अंगीक्रियते। तर्हि विधिमुखेन प्रवृत्तिः
पक्षः अस्तु अथवा निषेधमुखेन प्रवृत्तिपक्षः, तत्र उभयत्रापि अश्रुतकल्पना तु कर्तव्या एव भवति। यत्र संघाते पूर्वो भागः पदं तस्य चेत् तर्हि समासस्यैव इति अर्थबोधकं किंचित् पदं न श्रुतं वर्तते। अपरश्च तेन वाक्यस्य प्रातिपदिक संज्ञा न भवति। तर्हि वाक्यस्य प्रातिपदिक संज्ञा न भवति, एतादृशार्थ बोधकमपि किंचित् पदं कृत्तद्धित समासाश्च इति सूत्रे न वर्तते। तर्हि तस्यापि यत् पदं न श्रुतं वर्तते तदर्थस्यापि कल्पना कर्तव्या भवति। अधुना अयम् अर्थः कथं निर्गतो भवति चेत् यदा विधि मुखेन प्रवृत्तिः अंगीक्रियते नियमशास्त्राणां, तदा नियम्य शास्त्रीयोद्देश्यतावच्छेदक व्याप्यम नियामक शास्त्रीयोद्देश्यतावच्छेदक व्यापकंच यद्रूपम तद्रूपावच्छिन्नातिरिक्तत्वेन नियम्य शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ने संकोचः यदा क्रियते तदा नियमशास्त्राणां विधिमुखेन प्रवृत्तिः इत्युच्यते। पश्यन्तु, अत्र सर्वत्र नियम्य नियामक भावस्थले व्यर्थता प्रयोजकं यत् शास्त्रं भवति तत् नियम्य शास्त्रम् इति उच्यते। समास ग्रहणस्य व्यर्थता प्रयोजकं शास्त्रं भवति अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति शास्त्रं, तत् नियम्य शास्त्रं वर्तते। नियामक शास्त्रम् अस्ति समास इति। तर्हि नियम्य शास्त्रीयोद्देश्यतावच्छेदक व्याप्यम नियम्य शास्त्रं वर्तते अर्थवद धातुर प्रत्ययः प्रातिपदिकम्, तदीयोद्देश्यतावच्छेदकं भवति धातु भिन्न प्रत्यय भिन्न प्रत्ययान्त तदादि भिन्नार्थवत् शब्द स्वरूपत्वम् तस्य व्याप्यम्। एवंच नियामक शास्त्रं वर्तते समास शास्त्रं, तस्य उद्देश्यतावच्छेदकं भवति समासत्वम्। तद् व्यापकं रूपं वर्तते पूर्वभाग पद घटितत्वम्। पूर्वभाग पद घटितत्वम् अर्थवत् शास्त्रीयोद्देश्यतावच्छेदक व्याप्यम् अथ च समास शास्त्रीयोद्देश्यतावच्छेदक व्यापकंच रूपं भवति पूर्वभाग पद घटितत्वम्। तद्रूपावच्छिन्नं पूर्वभाग पद घटितम्। तदतिरिक्तत्वेन नियम्य शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ने संकोचः, अर्थात पूर्वभाग पद घटितातिरिक्तत्वेन अर्थवत् शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ने संकोचः क्रियते। अर्थात संकोचः क्रियते इत्युक्ते अर्थवत् सूत्रस्य यः अर्थः वर्तते तस्मिन् अर्थे पूर्वभाग पद घटितातिरिक्तम् अयम् अर्थः योजनीयः। तर्हि योज्यते चेत् अधुना अर्थवत् सूत्रस्य अर्थः कीदृशः भवति? पूर्वभाग पद घटितातिरिक्तं धातु भिन्नं प्रत्यय भिन्नं प्रत्ययान्त तदादि भिन्नं अर्थवत् शब्द स्वरूपं प्रातिपदिक संज्ञकं भवति। तर्हि इदानीं रामो गच्छति इति वाक्यस्यापि प्रातिपदिक संज्ञा न प्राप्ता, यतोहि रामो गच्छति इदं वाक्यं पूर्वभाग पद घटितमेव वर्तते। रामो गच्छति इत्यस्मिन् वाक्ये द्वौ भागौ स्तः, रामः इति एकः भागः, गच्छति इति अपरः भागः। तर्हि पूर्वभागः यः राम इति तत् पदमस्ति, एवञ्च पूर्वभाग पद घटितमेव इदं वाक्यं वर्तते, पद घटितातिरिक्तं नास्ति। अतः वाक्यस्यापि प्रातिपदिक संज्ञा न प्राप्ता। राजन् ङस् पुरुषु इति समासस्यापि प्रातिपदिक संज्ञा न प्राप्नोति,
यतो हि राजनङस् इति पदं वर्तते तद् घटितमेव राजनङस् पुरुषसु अयं समुदायः वर्तते। तर्हि संकोचे क्रियमाणे वाक्यस्यापि प्रातिपदिक संज्ञा न प्राप्नोति, समासस्यापि प्रातिपदिक संज्ञा न प्राप्नोति। समासस्य तु प्रातिपदिक संज्ञा समास ग्रहणात् भवति, वाक्यस्य प्रातिपदिक संज्ञा कृत तद्धित समासाश्च इति सूत्रेणापि न भवति, अर्थवत् धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रेणापि न भवति, तेन वाक्यस्य व्यावृत्तिः सिद्ध्यति इति धियैव सिद्धान्त कौमुद्यां यत्र संघाते पूर्वो भागः पदं तस्य चेत् तर्हि समासस्यैव इति नियमसद् शरीरम् एवं च नियमस्य व्यावृत्तिञ्च श्रीमान् दीक्षितः प्रदर्शितवान्। तर्हि अधुना वाक्यस्य प्रातिपदिक संज्ञा न भवति इति नयाध्याहारः अश्रुत कल्पना च परिसंख्या विधौ अर्थात नियम विधौ करणीयो भवति, किंतु यदा विधित्वं स्वीक्रियते तर्हि विधि पक्षे तु एतद् दूषणत्रयं न भवति, अतः विधि नियम संभवे विधिरेव ज्यायान्। तर्हि समास ग्रहणस्य विध्यर्थत्वमेव अस्तु, नियमार्थत्व नास्तु इति द्वितीयः हेतुः। तृतीयः हेतुः यत् प्रत्ययान्त तदादि पर्युदासः क्रियते तदापि राजनङस् पुरुषसु इति समुदायस्य अत्र विधि नियम संभवे विधिरेव ज्यायान्, विधिः कथं ज्यायान् भवति इति भवद्भिः अवगतं न वा? कश्चन वदतु, अत्र संशयः अस्ति कश्चन? नास्ति आचार्य। तर्हि अग्रे चलामः। आं महोदय। तर्हि इदानीं यदा प्रत्ययान्त तदादि पर्युदासः क्रियते, पूर्वपक्षी तृतीयं हेतुं वदति। यदा प्रत्ययान्त तदादि पर्युदासः क्रियते तदानीमपि राजनङस् पुरुषसु इत्यस्य पूर्वसूत्रेण अर्थात अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिक संज्ञा वक्तुं न शक्यते। कथं? तर्हि चणक समुदायो चणको न इति वाक्यस्य प्रामाण्यं न भवति। एतादृशं वाक्यं प्रामाणिकं न भवति। बह्निना सिंचति इदं वाक्यं प्रामाणिकं भवति? न भवति। बह्निना वृक्षान् सिंचति इदं वाक्यं प्रामाणिकम् अस्ति? नास्ति। कथं? योग्यतायाः अभावात्। तद्वत् चणक समुदायो चणको न इदमपि वाक्यं प्रामाणिकं न भवति। कथं न भवति? तदर्थं कः नियमः? तर्हि एकः नियमः वर्तते, व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः नांगीक्रियते। पुनः वदामि, व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताकः प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताकः भेदः नांगीक्रियते। यस्य भेदः उच्यते स भेदस्य प्रतियोगी भवति। यत्र भेदः भवति स भेदस्य अनियोगी भवति। यथा घटो न पटः, घटो न पटः। घटे यदि पटभेदः उच्यते तर्हि पटभेदस्य प्रतियोगी भवति पटः, पटभेदस्य अनियोगी भवति घटः। चणक समुदाये यदि प्रत्येकं चणक भेदः उच्यते, प्रत्येकम् इत्युक्ते एकैकस्य चणकस्य भेदः। चणक समुदाये
यदि प्रत्येकं चणक भेदः उच्यते तर्हि प्रत्येकं चणक भेदस्य प्रतियोगी भवति प्रत्येकं चणकम्, अनियोगी भवति चणक समुदायः। तर्हि यत्र अनियोगितावच्छेदको धर्मः द्वित्वं, त्रित्वं, चतुष्टयत्वं, समुदायत्वं वा भवति स धर्मः व्यासज्य वृत्ति धर्मः कथ्यते। व्यासज्य वृत्ति धर्मः इत्युक्ते प्रत्येका वृत्ति धर्मः व्यासज्य वृत्ति धर्मः। यह धर्मः एकैकस्मिन् न तिष्ठति स धर्मः व्यासज्य वृत्ति धर्मः। यथा द्वित्वं, द्वित्वं कुत्र स्थास्यति? एकस्मिन् द्वयोः वा? द्वयोः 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 त्रित्वं कुत्र स्थास्यति? एकस्मिन् त्रिषु वा? त्रिषु त्रिषु तर्हि व्यासज्य वृत्ति धर्मः द्वित्वं, त्रित्वं, समुदायत्वं। यतो हि समुदायः एकस्य समुदायः न भवति, अपितु द्वयोः त्रयाणां वा समुदायः। न्यूनातिन्यूनं समुदाये द्वौ तु भवेतामेव। अतः द्वित्वं, समुदायत्वं, त्रित्वं एते धर्माः व्यासज्य वृत्ति धर्माः। तर्हि यत्र अनियोगितावच्छेदकः धर्मः व्यासज्य वृत्ति धर्मः भवति, एवञ्च प्रतियोगितावच्छेदको धर्मः तत्तद् व्यक्तित्वं भवति। स भेदः व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः कथ्यते। पुनः एक बारं बोधयामि। घटो न पटः, यदि घटे पट भेदः उच्यते तर्हि अयं भेदः कीदृशः अस्ति? पटत्वावच्छिन्न प्रतियोगिताक घटत्वावच्छिन्ना नियोगिताक भेदः। मठः न घटः, अयं भेदः कीदृशः भविष्यति? यदि पट भेदः उच्यते तर्हि अयं भेदः कीदृशः भविष्यति? वदतु। विद्यालये यदि घट भेदः उच्यते तर्हि अयं भेदः कीदृशः? विद्यालये यदि घट भेदः उच्यते तदा अधुना नूतनः छात्रः वदेत्। यः अत्र नूतनः अस्ति सः वदेत्। वदतु। घटत्वावच्छिन्न प्रतियोगिता का भेदः न विद्यालये यदि घट भेदः उच्यते तर्हि अयं भेदः कीदृशः? विद्यालये हाँ वदतु वदतु। विद्यालयत्वावच्छिन्न प्रतियोगिताकः घटत्वावच्छिन्नानुयोगिताकः अभावः। तर्हि विद्यालय भेदः घटे उच्यते। यदि घट भेदः विद्यालये उच्यते, विद्यालयः घटो न, तदा अयं भेदः कीदृशः? विद्यालये यदि घट भेदः उच्यते तदा अयं भेदः कीदृशः? वदतु। घटत्वावच्छिन्न प्रतियोगिताकः विद्यालयत्वावच्छिन्नानुयोगिताकः भेदः। साधु। तर्हि यदि चणक समुदाये प्रत्येकं चणक भेदः उच्यते तर्हि अत्र चणक प्रत्येकं चणक भेदस्य प्रतियोगी कः अस्ति? उत्तम जी वदतु। चणकः प्रत्येकं चणकः।
प्रत्येकं चणक भेदस्य प्रतियोगी कः वर्तते? प्रत्येकं चणकः। अनियोगी कः अस्ति? चणकसमुदायः। अनियोगितावच्छेदको धर्मः व्यासज्यवृत्तिधर्मः। न समुदायत्वम् एवं वक्तव्यम्। अनियोगितावच्छेदको धर्मः समुदायत्वम्। समुदायत्वं व्यासज्य धर्मः वर्तते। तर्हि चणक समुदायो चणको न, अयं भेदः कीदृशः भविष्यति? व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक, अर्थात समुदायत्वावच्छिन्ना नियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः। चणक समुदायो चणको न, यदि चणक समुदाये प्रत्येकं चणक भेदः उच्यते तर्हि अयं भेदः कीदृशः भविष्यति? उत्तम जी वदतु। समुदायत्वावच्छिन्न प्रतियोगिताक प्रत्येक वृत्ति धर्मानुयोगिताक। विपरीतम् उक्तम्। अधुना हाँ वदतु। समुदायत्वावच्छिन्न अनुयोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः। पुनः वदतु। समुदायत्वावच्छिन्ना नियोगिताकः प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताकः भेदः वर्तते चणक समुदायो चणको न इति भेदः। अयं भेदः कीदृशः वर्तते? समुदायत्वावच्छिन्न अनुयोगिताकः प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताकः भेदः। प्रत्येकं चणक भेदः। तर्हि अयं भेदः व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः कथ्यते। प्रत्येकं चणक भेदः, प्रत्येकं चणक भेदः व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः कथ्यते। तर्हि एतादृशः भेदः नाङ्गीक्रियते, तेन चणक समुदायो चणको न इति वाक्यस्य प्रामाण्यं न भवति। इदानीं राजनङस्पुरुषु अयं यः समुदायः स प्रत्ययान्त तदाद्योः समुदायः वर्तते। अत्र द्वौ प्रत्ययान्त तदादी स्तः द्वयोः समुदायः संभवति। तर्हि अत्र राजनङस्पुरुषु अयं समुदायः कीदृशः वर्तते? प्रत्ययान्त तदादि समुदायः। राजनङस्पुरुषु अयं समुदायः कीदृशः? अस्मिन् समुदाये द्वौ प्रत्ययान्त तदादि स्तः इति ध्यातव्यम्। तर्हि राजनङस्पुरुषु इति प्रत्ययान्त तदादि समुदाये प्रत्ययान्त तदादि न अयं भेदः उच्यते। तर्हि भेदस्य प्रतियोगी भवति प्रत्येकं प्रत्ययान्त तदादि, अनियोगी भवति द्वयोः प्रत्ययान्त तदाद्योः समुदायः। अनियोगिता प्रत्ययान्त तदादि समुदाये अनियोगितावच्छेदको धर्मः द्वित्वम्। द्वित्वं व्यासज्य वृत्ति धर्मः वर्तते। एवञ्च प्रत्ययान्त तदादि न अयं भेदः कीदृशः भविष्यति? व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः। तर्हि व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः नाङ्गीक्रियते। अतएव चणक समुदायो चणको न, तण्डुल राशिः तण्डुलः न इति प्रतीतिः न भवति। अतः चणक समुदायो चणको न, तण्डुल राशिः तण्डुलो न इत्यादेः वाक्यस्य प्रामाण्यापत्तिवारणाय व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः नैव अंगीक्रियते। तर्हि अत्रापि राजनङस्पुरुषु अयं समुदायः द्वयोः प्रत्ययान्त तदाद्योः समुदायः वर्तते।
अस्मिन् समुदाये द्वौ अंशौ स्तः राजनङस् इति एकः अंशः अयम् एकः प्रत्ययान्त तदादि पुरुषु अयं द्वितीयः प्रत्ययान्त तदादि द्वयोः समुदायः वर्तते राजनङस् पुरुषु इति तर्हि प्रत्ययान्त तदादि समुदाये यदि प्रत्ययान्त तदादि न इति प्रतीति साक्षिकः भेदः उच्यते तर्हि अयं भेदः व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदो भवति सच भेदः नैव अंगीक्रियते अतएव चणक समुदायो चणको न इत्यादि वाक्यानां प्रामाण्यं न भवति। अयं पूर्व पक्षिणां पक्षतः तृतीयः हेतुः तस्मात् समास ग्रहणस्य विध्यर्थत्वमेव अस्तु तच्च प्रत्ययान्त मात्र पर्युदासेपि संभवति। तर्हि किमर्थं प्रत्ययान्त तदादि पर्युदासः तर्हि इदानीं सिद्धान्तिना वक्तव्यं यत् यदि अर्थवत् सूत्रे प्रत्ययान्त तदादि पर्युदासः न क्रियते तर्हि दोषाः सन्ति। वैयाकरणानां पक्षतः मुख्यः दोषः कः दातव्यः तर्हि लक्ष्या सिद्धि रूपः दोष एव मुख्यः दोषः वैयाकरणानां। यदि कस्यचित् लक्ष्यस्य सिद्धिः न भवति तर्हि स अकाट्यो दोषः। यतो हि लक्ष्यः इत्युक्ते प्रयोगः लक्ष्यम् इत्युक्ते प्रयोगः प्रयोगस्तु वैयाकरणैरपि क्रियते मीमांसकैरपि क्रियते बौद्धैरपि क्रियते नैयायिकैरपि क्रियते प्रयोगस्तु करणीय एव। अधुना परं तस्य प्रयोगस्य सिद्धिः केन शास्त्रेण करणीया व्याकरणशास्त्रेणैव। तर्हि वैयाकरणानां पक्षतः मुख्यः यः अकाट्यः दोषः स लक्ष्या सिद्धि रूपः दोषः। अतएव तत्तत् शेखर ग्रंथेषु भवद्भिः पठितं स्यात् रप्रत्याहार खंडन निरूपणावसरे नागेशैः भाष्योक्तस्य तृतीयस्य हेतोः अव्यापकत्वापत्तिम् उद्भाव्य मामांस्त्रायस्व इत्यत्र दोषः दत्तः स्वस्ति इत्यत्र दोषः दत्तः इत्युक्ते लक्ष्या संग्रह रूपः दोषः दत्तः। तर्हि अत्रापि यदा पूर्व पक्षिणा त्रयः हेतवः दर्शिताः तदा वैयाकरणैः यः मुख्यः दोषः स एव दोषः दीयते लक्ष्या संग्रह रूपः दोषः। यदि प्रत्ययान्त तदादि पर्युदासः न क्रियते तर्हि परम गार्ग्यायणः इति प्रयोगस्य सिद्धिः न स्यात्। अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रे यदि प्रत्ययान्त तदादि पर्युदासः न क्रियते तदा परम गार्ग्यायणः इति प्रयोगस्य सिद्धिः न स्यात्। अधुना अस्य प्रयोगस्य सिद्धिः कथं भवति पुनश्च सिद्धिः कथं न स्यात् इति किञ्चित् उच्यते। सिद्धिः कथं भवति इति गर्गस्यापत्यं गार्ग्यः गर्ग शब्दात् गर्गादिभ्यो ञ इति सूत्रेण ञ प्रत्यय कृते आदि वृद्धौ प्रातिपदिक संज्ञायां प्रातिपदिक कार्ये च कृते गार्ग्यः परमश्चासौ गार्ग्यश्च इति परम गार्ग्यः इति समानाधिकरण समासः। परम गार्ग्यस्यापत् युवापत्यम् इति विग्रहे परम गार्ग्य घटक गार्ग्य शब्दात् ययोश्च इति सूत्रेण फक् प्रत्ययः तस्य स्थाने आयनादेशः तर्हि परम गार्ग्य आयन इति स्थिते प्रातिपदिक कार्ये सुप्रत्यये रुत्व विसर्गे परम गार्ग्यायणः। तर्हि
अत्र फक् प्रत्ययः परमगार्ग्यायणः अयं प्रयोगः येन विधिस्तदन्तस्य इति सूत्रभाष्ये भगवता भाष्यकृता कृतः। प्रत्यय ग्रहणे यस्मात् स विहितस्तदादेश तदन्तस्य ग्रहणम् इति परिभाषायाः प्रयोजन निरूपणावसरे प्रत्यय ग्रहणं चा पंचम्याः इत्यस्मिन् वार्तिके नाडायनः गार्ग्यायणः परमगार्ग्यायणः नाडायनः इत्यादीनि उदाहरणानि भाष्यकारैः प्रदत्तानि। तस्मात् परमगार्ग्यायणः अयं प्रयोगः प्रामाणिकः, प्रयोग विषये न संदेहः। यतोहि भाष्यकारैरेव परमगार्ग्यायणः परमनाडायनः अयं प्रयोगः कृतो वर्तते। अधुना परमगार्ग्यायणः इति प्रयोगस्य सिद्धिः कर्तव्या। यदा अर्थवत् सूत्रे प्रत्ययान्त तदादि पर्युदासः न क्रियते तदा परमगार्ग्यायणः इति प्रयोगस्य सिद्धिः न भवति। कथम् अयं प्रयोगः कथं साधितः इति मनसि धारणीयम्। यतोहि परमगार्ग्यस्य युवापत्यम् इति विग्रहे परमगार्ग्य घटक गार्ग्य शब्दादेव यययोश्च इति सूत्रेण फक् प्रत्ययः। यतोहि यययोश्च इति सूत्रस्य अर्थः ययन्त तदादेः, अयन्त तदादेश्च युवापत्यम् इत्यर्थे फक् भवति। तर्हि गर्गादिभ्यो यय इति सूत्रेण यय प्रत्ययः कस्मात् कृतः वर्तते? परम गर्ग शब्दात् वा? गर्ग शब्दात्। तर्हि ययन्त तदादि भवति गार्ग्य। तर्हि यययोश्च इति सूत्रस्य अर्थः ययन्त तदादेः अयन्त तदादेश्च फक् भवति युवापत्यम् इत्यर्थे। अतः भाष्यकारैः परम गार्ग्य घटक गार्ग्य शब्दादेव फक् प्रत्ययः विहितः। परम गार्ग्यस्य युवापत्यम् इति विग्रहे परम गार्ग्य घटक गार्ग्य शब्दात् फक् प्रत्ययः यययोश्च इति सूत्रेण। तर्हि परम गार्ग्य ङस् फक् इति स्थितिः जाता। इदानीं सुपो धातु प्रातिपदिकयोः इति सूत्रेण प्रातिपदिकाव्यवस्य सुपः लुक् विधानार्थं परम गार्ग्य ङस् फक् इत्यस्य प्रातिपदिक संज्ञा वक्तव्या। सा च प्रातिपदिक संज्ञा अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रे यदा प्रत्ययान्त तदादि पर्युदासः न क्रियते तदा भवितुं नार्हति। पश्यामः कथम्। अधुना पूर्व पक्षानुसारेण प्रत्ययान्त पर्युदास एव अस्ति। तर्हि प्रत्ययान्त पर्युदास पक्षे कथं प्रातिपदिक संज्ञा न भवति, प्रत्ययान्त तदादि पर्युदास पक्षे च कथं प्रातिपदिक संज्ञा भवति। तर्हि इदानीं प्रत्ययान्त पर्युदास एव स्वीक्रियते। तथा सति सूत्रार्थः धातु भिन्नं प्रत्यय भिन्नं प्रत्ययान्त भिन्नं अर्थवत् शब्द स्वरूपं प्रातिपदिक संज्ञं स्यात्। तर्हि परम गार्ग्य ङस् फक् अयं यः समुदायः स धातु भिन्नः वर्तते, प्रत्यय भिन्नः अस्ति, किंतु प्रत्ययान्त भिन्नः न वर्तते। उत्तम जी, परम गार्ग्य ङस् फक् अयं समुदायः प्रत्ययान्त भिन्नः प्रत्ययान्तो वा? प्रत्ययान्त भिन्नः। परम गार्ग्य ङस् फक् फक् अयं समुदायः प्रत्ययान्त भिन्नः प्रत्ययान्तो वा? प्रत्ययान्तः। मनसि धारयन्तु। प्रत्ययान्त इत्यस्य अर्थः प्रत्ययः अन्तावयवः यस्य समुदायस्य स प्रत्ययान्तः। तर्हि परम गार्ग्य ङस् फक् अस्य समुदायस्य अन्तावयवः कः अस्ति?
फक् फक् प्रत्ययः फक् प्रत्ययः अस्ति न वा? अस्ति। अस्ति। तर्हि परम गार्ग्य ङस् फक् अयं समुदायः प्रत्ययान्त एव वर्तते, प्रत्ययान्त भिन्नः नास्ति। तस्मात् प्रत्ययान्त पर्युदास पक्षे अर्थवत् सूत्रेण प्रातिपदिक संज्ञा भवितुं नार्हति। यदा प्रत्ययान्त तदादि पर्युदासः क्रियते तदा तु प्रातिपदिक संज्ञा भवितुं अर्हति। कथं? प्रत्ययान्त तदादि पर्युदास पक्षे पूर्वोक्तः अर्थस्तु अस्त्येव, केवलं प्रत्ययान्त तदादि भिन्नम् अर्थवत् शब्द स्वरूपं प्रातिपदिक संज्ञकं भवति। तर्हि परम गार्ग्य ङस् फक् अयं समुदायः प्रत्ययान्त तदादि समुदायः नास्ति। पुनः एकवारं स्मारयामि, प्रत्ययान्त तदादि समुदायः स एव समुदायः कथ्यते यस्य समुदायस्य अन्ते प्रत्ययः तस्य प्रत्ययस्य प्रकृतिश्च आदौ तस्य समुदायस्य भवति, तर्हि स एव समुदायः प्रत्ययान्त तदादि समुदायः। यस्मात् प्रत्यय विहितः स आदौ प्रत्ययश्च तद् विहितः प्रत्ययश्च अन्तावयवः यस्य समुदायस्य स समुदायः प्रत्ययान्त तदादि समुदायः। अत्र पश्यन्तु, फक् प्रत्ययः कस्मात् विहितः? गार्ग्य ङस् परम गार्ग्य घटक गार्ग्य शब्दात् फक् प्रत्ययः विहितः। परम गार्ग्य घटक गार्ग्य शब्दात् फक् प्रत्ययः विहितः। तर्हि फक् प्रत्ययस्य प्रकृतिः वर्तते गार्ग्य ङस् इति। स आद्यावयवः परम गार्ग्य ङस् फक् इति समुदायस्य अस्ति? नास्ति। नास्ति। गार्ग्य ङस् अस्मिन् समुदाये कुत्र वर्तते? वदन्तु। संकोचः न करणीयः, वदन्तु, अहं पुनः पुनः बोधयिष्यामि। गार्ग्य ङस् अयम् अस्मिन् समुदाये कुत्र स्थितः अस्ति? पश्यन्तु, अत्र अस्ति परम गार्ग्य ङस् फक्। परम गार्ग्य ङस् फक्, अत्र फक् अन्ते अस्ति, परम गार्ग्य इति मध्ये वर्तते, आदौ गार्ग्य ङस् इति मध्ये अस्ति, आदौ अस्ति परम। तर्हि प्रत्ययः अन्तावयवे तु अस्ति, किन्तु स प्रत्ययः यस्मात् विहितः, कस्मात् विहितः? परम गार्ग्य घटक गार्ग्य शब्दात् विहितः। स गार्ग्य शब्दः अस्य समुदायस्य आदौ नास्ति। आदौ कः वर्तते? परम शब्दः। परम शब्दः फक् प्रत्ययस्य प्रकृतिः नास्ति। फक् प्रत्ययस्य या प्रकृतिः वर्तते गार्ग्य ङस्, स अस्य समुदायस्य आद्यावयवः नास्ति। तस्मात् परम गार्ग्य ङस् फक् अयं समुदायः प्रत्ययान्त तदादि समुदायः न भवति। अतः प्रत्ययान्त भिन्नः एवंच अर्थवान् अपि अस्ति इति कृत्वा तस्य प्रातिपदिक संज्ञा भवति। प्रातिपदिक संज्ञायां सत्यां सुपो धातु प्रातिपदिकयोः इति सूत्रेण ङस् प्रत्ययस्य लुग् भवति। तथा च फकः स्थाने आयनादेशे अणत्वे च कृते पुनः एकदेश विकृतम् अनन्यवत् इति सूत्रेण प्रातिपदिक संज्ञायां सुप्रत्यये रुत्व विसर्गे परमगार्ग्यायणः इति प्रयोगः सिद्ध्यति। अतः परमगार्ग्यायण इति प्रयोग सिद्ध्यर्थम् अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रे प्रत्ययान्त तदादि पर्युदास एव करणीयः। प्रत्ययान्त पर्युदासे क्रियमाणे परमगार्ग्यायणः इति प्रयोगस्य सिद्धिः न भवति इति सिद्धान्ती वदति। तदुपरि पूर्वपक्षी वदति, भोः अस्माभिः प्रत्ययान्त पर्युदासे एव क्रियते, तथापि परमगार्ग्य ङस् अण् इत्यस्य प्रातिपदिक संज्ञा अर्थवत् सूत्रेण न भवति चेत्
न भवतु। कृत तद्धित समासाश्च इति सूत्रे तद्धित ग्रहणं कृतं वर्तते, अतः तद्धितान्तत्वात् प्रातिपदिक संज्ञा भविष्यति। तर्हि सिद्धान्ती वदति यत् कृत तद्धित समासाश्च इति सूत्रस्य कृदन्तस्य तद्धितान्तस्य समासस्य वा प्रातिपदिक संज्ञा भवति। अयम् एव अर्थः नास्ति, अपितु कृत तद्धित समासाश्च इति सूत्रार्थ निरूपणावसरे भाष्यकारैः अत्र प्रत्यय ग्रहणे यस्मात् सविहितस्तदादेश तदन्तस्य ग्रहणम् इत्यनया परिभाषया तदाद्यं सस्य उपस्थितिं कृत्वा तदादि विशेष्यक तदंत विधिंच कृत्वा कृदंत तदादेः तद्धितांत तदादेः समासस्य च प्रातिपदिक संज्ञा स्यात्। अयम् अर्थः अंगीकृतः। किमर्थम्? केवलं तद्धितान्तस्य प्रातिपदिक संज्ञा स्यात्, तर्हि अयमेव अर्थः स्यात्। तर्हि तद्धितान्त इत्यस्य अर्थः तद्धित प्रत्ययः अन्तावयवो यस्य समुदायस्य स समुदायः तद्धितान्तः, तस्य प्रातिपदिक संज्ञा भवति। तथा सति देवदत्तो गार्ग्य, अत्र सुप्रत्ययः नास्ति, केवलं देवदत्तो गार्ग्य वाक्य संस्कार पक्षे। गर्गस्य अपत्यं देवदत्तः, तस्य अर्थः। तर्हि देवदत्तो गार्ग्य, अयं समुदायः गार्ग इत्यत्र गर्गादिभ्यो यय इति सूत्रेण गर्ग शब्दात् यय प्रत्ययः विहितः। तर्हि गार्ग इत्यत्र यः यकारः स अय यय प्रत्यय बोध्यः यकारः तद्धित संज्ञको वर्तते। अतः तद्धित प्रत्ययः अन्तावयवः यस्य समुदायस्य स समुदायः तद्धितान्त इति उच्यते। तर्हि देवदत्तो गार्ग्य अयं समुदायः तद्धितान्तः अस्ति न वा? अस्ति। तर्हि तस्यापि प्रातिपदिक संज्ञा स्यात्। तर्हि देवदत्त शब्दात् विहितस्य सुप्रत्ययस्य सुपोधातु प्रातिपदिकयोः इति सूत्रेण लुगापत्तिः। अतः भाष्यकारैः प्रत्यय ग्रहणे यस्मात् स विहितस्तदादेश तदन्तस्य ग्रहणम् इत्यनया परिभाषया तदादिः इत्यंशस्य उपस्थितिं कृत्वा तद्धितान्त तदादेः प्रातिपदिक संज्ञा भवति। अयम् अर्थः अंगीकृतः। अधुना देवदत्तो गार्ग्य अयं समुदायः तद्धितान्त तदादि न वर्तते, यतोहि तद्धित प्रत्ययः यस्मात् विहितः स आद्यावयवः तद्धित प्रत्ययश्च अन्तावयवः यस्य समुदायस्य स एव समुदायः तद्धितान्त तदादि समुदायः। तर्हि गार्ग्य अयं समुदायः तद्धितान्त तदादिः वर्तते, यतोहि यय प्रत्यय गर्गादिभ्यो यय इति सूत्रेण यय प्रत्ययः गर्ग शब्दात् विहितः, स आद्यावयवः यय प्रत्ययश्च अन्तावयवः गार्ग्य इत्यस्य वर्तते। अतः गार्ग्य शब्दः तद्धितान्त तदादिः अस्ति। देवदत्तो गार्ग्य इति शब्दः तद्धितान्त तदादि न वर्तते, यतोहि यय प्रत्ययः देवदत्त गर्ग इत्यस्मात् न विहितः, न वा देवदत्त शब्दात् विहितः। अतः देवदत्तो गार्ग्य इति शब्दस्य आद्यावयवः देवदत्तः अस्ति अथवा देवदत्तो गर्ग इति वर्तते। स च यह प्रत्ययस्य प्रकृतिः नास्ति इति कृत्वा देवदत्तो गार्ग्य इति तद्धितान्त तदादिः नास्ति। तस्मात् तस्य प्रातिपदिक संज्ञायाः आपत्तिः न वर्तते। एवञ्च देवदत्तो गार्ग्य इत्यस्य प्रातिपदिक संज्ञायाः आपत्तिं वारयितुं भाष्यकारैः तद्धित इत्यस्य तद्धितान्त तदादेः प्रातिपदिक संज्ञा स्यात् अयम् अर्थः अंगीकृतः। तर्हि अधुना परम गार्ग्य नस् फक् इत्यत्र तद्धितान्त तदादिः कः अस्ति? कः वक्तुं प्रभवति? तद्धितान्त तदादिः कः अस्ति? केवलं गार्ग्य इति गार्ग्य शब्दः। नस् फक्। गार्ग्य नस् फक् अयम् एव तद्धितान्त तदादिः वर्तते। परम गार्ग्य नस् फक् अयं तद्धितान्त तदादिः नास्ति। अतः उत्तर सूत्रे तद्धित ग्रहणेनापि तस्य प्रातिपदिक संज्ञा भवितुं नार्हति। तस्मात् अर्थवत् सूत्रेणापि प्रातिपदिक संज्ञा न जाता, कृत तद्धित समासाश्च इति सूत्रेणापि प्रातिपदिक संज्ञा न जाता। तर्हि अत्र ङस् प्रत्ययस्य लुक् न स्यात्। एवञ्च लुगभावे परम गार्ग्यायणः इति प्रयोगस्य सिद्धिः न स्यात्। तदर्थम् अत्र
अर्थवत् सूत्रे प्रत्ययान्त तदादि पर्युदासः कर्तुं शक्यते इति सिद्धान्ती वदति। तदुपरि पूर्वपक्षी वदति भोः परमगार्ग्यायणः इति प्रयोगस्य सिद्धिः अन्यथापि अस्माभिः कर्तुं शक्यते, तदर्थं प्रत्ययान्त तदादि पर्युदासः नैव अपेक्षते। कथम्? अधुना गर्गस्यापत्यं गार्ग्यः, गार्ग्यस्य युवापत्यम् इति विग्रहे गार्ग्य शब्दात् ययोश्च इति सूत्रेण फक् प्रत्यये विभक्ति लोपे प्रातिपदिक कार्ये गार्ग्यायणः इति प्रयोगः भवितुमर्हति। तस्य तद्धितान्त तदादित्वात् प्रातिपदिक संज्ञा अपि भवितुमर्हति। एवञ्च परमश्चासौ गार्ग्यायणश्च इति परमगार्ग्यायणः इति समानाधिकरण समासेन परमगार्ग्य भाष्यकारैः कृतस्य परमगार्ग्यायण शब्दस्य सिद्धि अस्माभिः कर्तुं शक्यते। तर्हि अस्य प्रयोगस्य सिद्ध्यर्थं तद्धितान्त तदा प्रत्ययान्त तदादि पर्युदासः नैव अपेक्षितो भवति इति पूर्वपक्षी वदति। तदुपरि पुनः सिद्धान्ती तस्य समाधानं करिष्यति। तथा कर्तुं न शक्यते। भाष्यकारस्य कः अभिप्रायः एतत् सर्वम् अग्रिमव्याख्याने निवेदयिष्यामि। कालः अन्येऽहं सञ्जातः। अत्र जिज्ञासवः आमन्त्र्यन्ते। यदि काचित् जिज्ञासा अस्ति चेत् कृपया पृच्छन्तु इति। महोदय, हाँ, प्रत्ययान्त ददादिः पुनः प्रत्ययान्तः इत्यनयोः भेदः न बुद्धः। हाँ, हाँ, तदा यत्र उक्तं हाँ, वदन्तु वदन्तु। तत्र भवता उक्तं नियमार्थम् इति प्रतिपादनाय राजनगस् पुरुषसु इति उक्तं भवता। पुनः वृद्ध्यर्थम् इति प्रतिपादनाय राजनगस् पुरुषसु इति एकमेव उक्तं। पुनः भेदः कथम्? अहं यद् वदामि तद् अनुवदतु। यदा प्रत्ययान्त पर्युदासः क्रियते तदा समासग्रहणं विध्यर्थम्। वदतु किम् उक्तवान् अहं? यदा प्रत्ययान्त पर्युदासः क्रियते तदा समासग्रहणं विध्यर्थम्। यदा प्रत्ययान्त तदादि पर्युदासः क्रियते तदा समासग्रहणं नियमार्थम्। वदतु। पुनः कथयतु। यदा पुनः एकवारं वदामि, सावधानतया शृण्वन्तु प्रारम्भतः। यदा प्रत्ययान्त पर्युदासः क्रियते तदा समासग्रहणं विध्यर्थम्। वदतु। यदा प्रत्ययान्त पर्युदासः क्रियते तदा समासग्रहणं विध्यर्थम्। इत्युक्ते विधायकं भवति। आम्। यदा प्रत्ययान्त तदादि पर्युदासः क्रियते तदा समासग्रहणं नियमार्थं भवति। वदतु। यदा प्रत्ययान्त ददादि पर्युदासः क्रियते तदा समासग्रहणं नियमार्थं भवति। एतद् अवगतम्? आम्। अधुना प्रत्ययान्त अथ च प्रत्ययान्त तदाद्योः कः भेदः इति भवतां प्रश्नः। तर्हि प्रत्ययान्त इत्युक्ते प्रत्ययः अन्तावयवः यस्य समुदायस्य भवति स समुदायः प्रत्ययान्तः। प्रत्ययः अन्तावयवः यस्य समुदायस्य भवति स समुदायः प्रत्ययान्तः। प्रत्ययान्त शब्दस्य कः अर्थः? प्रत्ययः अन्त्यावयवः यस्य समुदायस्य सः प्रत्ययान्तः। प्रत्ययान्तः एवं खलु? प्रत्ययान्त तदादि इत्यस्य कः अर्थः? प्रत्ययः अन्तावयवः तस्य प्रकृतिः आद्यावयवः यस्य समुदायस्य स समुदायः प्रत्ययान्त तदादि। प्रत्ययान्त तदादि इत्यस्य कः अर्थः? प्रत्ययः अन्त्यावयवः तस्य प्रकृतिः आद्यावयवः यस्य समुदायस्य सः प्रत्ययान्त ददादिः। हाँ, तर्हि इदानीं भेदः कः अस्ति?
यह प्रत्ययान्तः वर्तते तत्र प्रत्ययस्य प्रकृतिः एव आद्यावयवः भवतु इति नियमः नास्ति। यह कश्चन भवेत्, यथा पश्यन्तु, देवदत्तो गच्छति, इदं वाक्यं वर्तते। अस्य वाक्यस्य अन्तावयवः वर्तते तिप् प्रत्ययः। देवदत्तो गच्छति, अस्मिन् वाक्ये अन्तावयवः कः अस्ति? टिप् प्रत्ययः। तिप् प्रत्ययः अस्ति। तर्हि देवदत्तो गच्छति अयं समुदायः प्रत्ययान्तः। अवगतम्? यस्य किंचित कालम् अनम्यूट कृत्वा तिष्ठन्तु। प्रत्ययः अन्तावयवः यस्य समुदायस्य स प्रत्ययान्तः। तर्हि देवदत्तो गच्छति। अत्र देवदत्तः इति सुबन्तं वर्तते, गच्छति इति तिङन्तम् अस्ति। सुबन्त तिङन्तयोः अयं समुदायः। अस्मिन् समुदाये अन्तावयवः अस्ति तिप्। तर्हि देवदत्तो गच्छति इति वाक्यस्य अन्ते कः अस्ति? टिप् इति अन्त्यावयवः अस्ति। स प्रत्ययः अस्ति न वा? आम् अस्ति। तर्हि देवदत्तो गच्छति अयं समुदायः प्रत्ययान्तः वर्तते, किन्तु प्रत्ययान्त तदादिः नास्ति। कथम्? अस्य समुदायस्य अन्तावयवः अस्ति इति प्रत्ययः इति भवद्भिरेव उक्तम्। आद्यावयवः कः वर्तते? देवदत्तः। आद्यावयवः कः अस्ति? देवदत्तः। देवदत्तः। तर्हि यस्मिन् समुदाये प्रत्ययः अन्तावयवः तस्य प्रत्ययस्य प्रकृतिः आद्यावयवो भवति, स एव समुदायः प्रत्ययान्त तदादिः। तर्हि तिप् प्रत्ययस्य प्रकृतिः का वर्तते? गम धातुः। तिप् प्रत्ययस्य प्रकृतिः का वर्तते? गम धातु। सः अस्य समुदायस्य आद्यावयवः अस्ति? नास्ति। कः अस्ति आद्यावयवः? देवदत्तः। देवदत्तः वर्तते। देवदत्तः न गम धातुः। तर्हि देवदत्तो गच्छति अयं समुदायः प्रत्ययान्तः सन्नपि प्रत्ययान्त तदादि न वर्तते। प्रत्ययान्त तदादि अस्ति गच्छति। अत्र पश्यन्तु, गच्छति इत्यत्र तिप् प्रत्ययः अन्तावयवः अस्ति, तस्य प्रकृतिः वर्तते गम धातुः, स च गच्छति इति समुदायस्य आद्यावयवः अस्ति। अतः गच्छति अयं समुदायः प्रत्ययान्त तदादिः वर्तते, किन्तु देवदत्तो गच्छति अयं समुदायः प्रत्ययान्तः सन्नपि प्रत्ययान्त तदादिः नास्ति। भेदः अवगतः? आं महोदय। हाँ, अधुना अपरः कश्चन अस्ति यस्य जिज्ञासा स्यात्? महोदय, हाँ, परम गार्ग्यायण शब्द घटित गार्ग्य शब्दात् फक् प्रत्ययः भवति। हाँ, तत्र किं समुदायो ह्यर्थः वा न तु तद् एकदेशः इति? तत् श्वः एवं कृत्वा प्रश्नः करणीयः। अनर्थकः। परम गार्ग्य घटक गार्ग्य शब्दे अर्थवान इत्युक्ते तत्र एकार्थी भाव रूपा शक्तिः नास्ति। यतोहि वृत्तिमत्वमेव अर्थवत्वं खलु। आम्। तर्हि समासे का वृत्तिः भवति? एकार्थी भाव रूपा वृत्तिः। तर्हि वृत्तिमत्वम् इत्युक्ते एकार्थी भाववत्वम्। तर्हि परम गार्ग्य इत्यत्रैव एकार्थी भावः अस्ति। गार्ग्य शब्दे एकार्थी भावः नास्ति, गार्ग्य शब्दः अनर्थकः। तर्हि तस्मात् फक् प्रत्ययः कथं भवितुमर्हति इति भवतां प्रश्नः। तत् अग्रिम व्याख्याने विस्तरेण अहं सरलया गिरा च निवेदयिष्यामि। अस्तु महोदय। महोदय, हाँ, पूर्वस्मिन् वर्गे भवद्भिः उक्तमासीत् यत् अर्थवत् धातुरः प्रत्यय प्रातिपदिकम् इति सूत्रे
एकः भागः आसीत् अप्रत्ययः तत्र भवता एकः शब्दः कृतः अशब्दः पुनः प्रत्ययशब्दः तत्र भवद्भिः उक्तमासीत् यत् असमस्तनयः क्रियायाम् एव अन्वयः भवति तत्र किं हाँ, प्रमाणम् अस्ति वा? साधुत्वम् अष्टकस्यास्य क्रियैवावधार्यताम् इति भूषण कारिका भवद्भिः पठिता? न पठितम्। ओहो, अतएव बोधयामि। तत्र असमस्तनयः क्रियायामेव अन्वयः भवति तत्र प्रतीतिरेव प्रमाणम्। यथा देवदत्तो न गच्छति इति वाक्यमस्ति, पश्यन्तु, देवदत्तो न गच्छति इति वाक्यमस्ति। अनेन वाक्येन अत्र नय वर्तते न वा? आम् वर्तते। तर्हि नया कस्य निषेधः क्रियते? देवदत्तस्य निषेधः क्रियते, गमन देवदत्त कर्तृक गमन क्रियायाः वा निषेधः क्रियते? कस्य निषेधः क्रियते? क्रियायाः निषेधः। क्रियाया निषेधः क्रियते। तर्हि निषेधः यावत् क्रियायाम् अन्वयः न स्यात्, संबंधः न स्यात्, तावत् क्रियायाः निषेधः नया कथं कर्तुं शक्यते? तर्हि असमस्तनयः क्रियायामेव अन्वयः इत्यत्र प्रतीतिरेव प्रमाणमस्ति। यथा पश्यन्तु, भवन्तः अत्र वर्गे पठन्ति, कश्चन एवमपि छात्रः अस्ति यः वर्गे न पठति। तर्हि एवं मन्यतां कश्चन देवदत्तः अस्ति, छात्रः देवदत्तः, छात्रस्य नाम वर्तते देवदत्तः, स अत्र कक्षायां न पठति अपितु प्रकोष्ठे उपविष्टः अस्ति। तर्हि वयं वदामः देवदत्तः कक्षायां न पठति। तर्हि अधुना नया कस्य निषेधः क्रियते? देवदत्तस्य निषेधः क्रियते। तद् वक्तुं न शक्यते, यतोहि देवदत्तः प्रकोष्ठे आसीनः वर्तते, अतः तस्य निषेधः कर्तुं न शक्यते। कक्षापि प्रचलन्ती अस्ति, अतः कक्षायाः अपि निषेधः कर्तुं न शक्यते। तर्हि अवशिष्टः कः? देवदत्त कर्तृक पठन क्रिया अवशिष्टा वर्तते, तस्याः क्रियायाः एव नया निषेधः क्रियते। तर्हि यावत् क्रियायाम् अन्वयः न स्यात्, अन्वयः इत्युक्ते संबंधः न स्यात्, तावत् पर्यन्तं निषेधः कथं कर्तुं शक्यते? यस्य निषेधः इत्युक्ते अभावः बोध्यते चेत् अभावे प्रतियोगिता संबंधेन अन्वयः भवति। घटाभावः उच्यते चेत् नयर्थ अभाव, घटो नास्ति इत्युक्ते नयर्थ अभावे घटस्य प्रतियोगिता संबंधेन अन्वयः भवति। अयं प्रतियोगिता संबंध एव अन्वयः इत्युच्यते। अन्वयः इत्युक्ते संबंधः। तर्हि संबंधं विना नया कस्यचित् अभावः बोधयितुं न शक्यते। यत्र संबंधः नास्ति, नयः देवदत्ते संबंधः नास्ति, तर्हि देवदत्तस्य अभावः न बोध्यते। कक्षायाः संबंधः नास्ति, तर्हि कक्षायाः अभावः न बोध्यते। भवन्तः अत्र पठन्ति, न क्रीडन्ति, तर्हि उत्तमः अत्र पठति, न क्रीडति। तर्हि अधुना उत्तमः न क्रीडति अस्मिन् वाक्ये नयपदं श्रूयमाणं वर्तते। तेन नया उत्तम महोदयस्य अभावः न बोध्यते, यतोहि उत्तम महोदयः अत्र पठन् अस्ति। तर्हि कस्य अभावः बोध्यते? उत्तम महोदय कर्तृक क्रीडन क्रियायाः अभावः बोध्यते। उत्तम महोदयः इदानीं पठन् अस्ति, तर्हि स न क्रीडति, अतः उत्तम महोदय कर्तृक क्रिया न भवति इत्यर्थः। तर्हि असमस्तनयः प्रतीत्यनुरोधात् क्रियायामेव अन्वयः। आम् महोदय, उत्तमम्। अपरः कश्चिदस्ति? अस्तु चेत् अत्रैव स्थापयामि। आदिशिवसमारम्भां शङ्कराचार्य मध्यमाम्
अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्पराम्। अस्मद्विद्या गुरूणां चरणारविन्दयोः साष्टाङ्गं प्रणिपत्य वाक्यपुष्पाञ्जलिं च विनिवेद्य अत्रैव विरमामि। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते